ಈಗೇನು ಸುದ್ದಿ? ಸೌಮಿತ್ರ ನಾಸ್ತಿ. ಸೌರಭ मम पुस्तकं नास्ति. पुस्तकं यूनिट टेस्ट मध्ये अर्धसत्रपरीक्षायां कियत्पर्यन्तमासीत्? प्रथमं किञ्चित् आसीत्. तर्हि आन्तं यावत् पञ्चमपरिच्छेदः. पञ्चमपरिच्छेदः आन्तं. पञ्चम एतावत्पर्यन्तमपि मम न क्लेशः. पठनं तु अस्ति एव भवतां. सम्प्रति यावत् जातं तावत्पर्यन्तमपि स्वीकर्तुं शक्यते. पठनीयं तु अस्ति एव. पठनीयमस्ति. सत्यं. मेमासस्य प्रथमसप्ताहे परीक्षा. महाराजः एव वक्ष्यति. एकस्मिन् सप्ताहे एव सर्वं भविष्यति. यूनिट् टेस्ट् यद्यद् भवति तत् सर्वं भवेत्. अस्माकम् उपमालङ्कारः. उपमालङ्कारस्य लक्षणम्. उपमा यत्र सादृश्यलक्ष्मीरुल्लसति द्वयोः. यत्र सादृश्यलक्ष्मीः उल्लसति द्वयोः. उपमा इति शब्दस्य अर्थः सादृश्यम्. सादृश्यं यत्र शोभाजनकं भवति तत्र तस्य अलङ्कारः इति नाम. सादृश्यं सर्वत्र शोभाजनकम् इति वक्तुं न शक्यम्. एषः वृक्षः सः वृक्ष इव अस्ति इति वाक्ये सादृश्यमेव उक्तमस्ति. एषः जनः सः जनः इव अस्ति सादृश्यमेव उक्तं चेदपि सादृश्यं शोभाजनकं नास्ति. सादृश्यं शोभाकारकम् अस्ति वा न वा इत्यत्र किं प्रमाणं? सहृदयाः प्रमाणम्. अन्यद् वक्तव्यं किमपि नास्ति. सहृदयाः एतत् सुन्दरम् इति कथयन्ति चेत् तत् सादृश्यं सुन्दरं. सहृदयाः एतत् सुन्दरं न इति कथयन्ति चेत् तत् न सुन्दरम् इत्यर्थः. सहृदया एव प्रमाणम्. यत्किञ्चित् खाद्यं तत् सम्यक् जातमस्ति इत्यत्र कः प्रमाणं भवति? यत्किञ्चित् खाद्यं द्रव्यमस्ति तत् एतत् सम्यक् अस्ति इत्यत्र किं प्रमाणम्? आलङ्कारिकाः यत्किमपि कथयन्ति इति मा स्वीकरोतु. युक्तियुक्तमस्ति. एतत् खाद्यं सम्यक् अस्ति इति किमपि सैण्टिफिक् किमपि अस्ति वा? यन्त्रं किमपि एवं योज्यते गच्छति एवं किमपि अस्ति वा? तथा नास्ति. स्वानुभवावसानं यद्यद् भवति तत् सर्वम् एवमेव तिष्ठति. शास्त्रतः तस्य निरुक्तिः न शक्यते. सुन्दरं सादृश्यं यत्र भवति तस्य सादृश्यस्य
उपमा इत्यलङ्कारः इति नाम। सुन्दरं सादृश्यं नास्ति चेत् केवलं सादृश्यं न अलङ्कारः। तस्मात् एषः सादृश्यलक्ष्मीः सादृश्यस्य शोभा यत्र द्वयोः भवति इति उक्तवान्। द्वौ इति शब्देन सह उपमानम् उपमेयम् इति अर्थद्वयं स्वीकरोति। उपमेयं नाम यः पदार्थः वर्ण्यते सः उपमेयः इति भवति। तत् वर्णनीयः विषयः उपमेयः। प्रकृतः वर्णनीयः उपमेयः। उपमेयस्य शोभायाः वर्धनार्थम् अप्रकृतः अन्यः पदार्थः स्वीक्रियते, तत् समानः पदार्थः तस्य उपमानम् इति नाम। उपमीयते अनेन इत्युपमानम्। विषयः यः वर्णनीयः अस्ति सः अनेन उपमीयते। उपमीयते अर्थात् तुलयति इत्युक्ते तुल्यते, तुलनं क्रियते। येन तुलनं क्रियते तत् उपमानम्। चन्द्रादिपदार्थाः उपमानम् इति उच्यते। मुखादिः उपमेयः इत्युक्ते। तत् वर्णनीयः विषयः उपमेयः इति शब्देन उच्यते। तस्य वर्णनकाले तुलनाय अन्यत् यत् स्वीक्रियते तत् उपमानम्। अप्रकृतं तद्भवति। प्रकृतम् उपमेयम्, अप्रकृतम् उपमानम्। तस्मादिदानीं किं जातं? द्वयोः नाम उपमानोपमेययोः मध्ये सप्तमी। यत्र सादृश्यलक्ष्मी सादृश्यस्य शोभा, लक्ष्मी शब्दस्य अर्थः शोभा। सादृश्यलक्ष्मीः सादृश्यस्य शोभा, सादृश्यस्य शोभा कदा भवति? सुन्दरं सादृश्यम् अस्ति चेत् सादृश्यस्य शोभा भवति। सुन्दरं सादृश्यम् इति फलति। सुन्दरं सादृश्यं यत्र उल्लसति, शोभते, विराजते तत्र उपमा इत्यलङ्कारः। सादृश्यस्य लक्ष्मीः यत्र उल्लसति तत्र उपमा। उदाहरणं तत्रैव अस्ति। हंसीव कृष्णते कीर्तिः स्वर्गङ्गाम् अवगाहति। कृष्णः इति कश्चन राजा, तस्य वर्णनम् अस्ति। हे कृष्ण, ते कीर्तिः हंसी इव स्वर्गङ्गाम् अवगाहते। तव कीर्तिः हंसी इव, हंसपक्षिणी या भवति सा इव ते कीर्तिः स्वर्गङ्गा, स्वर्गलोकगङ्गाम् अवगाहते प्रविशति। हंसपक्षिणः ये भूलोके भवन्ति ते वृष्टिकाले प्राप्ते सति भूलोकं त्यक्त्वा स्वर्गलोकं गमिष्यन्ति। वृष्टिकाले वृष्टिं न सहन्ते हंसाः, तस्मात् भूलोकं त्यक्त्वा स्वर्गलोकं गमिष्यन्ति। वृष्टिकालापगमात् परं पुनः आगमिष्यन्ति। तस्मात् स्वर्गलोकस्य गंगां प्रविशन्ति हंसाः। हंसी इति स्त्रीलिङ्गे प्रयोगः कृतः। कीर्तिशब्दः स्त्रीलिङ्गे अस्ति, तथा काम्बिनेशन् सम्यक् भवतु इति कारणात् स्त्रीलिङ्गे प्रयोगः कृतः। हंसी यथा स्वर्गङ्गां, स्वर् शब्दस्य अर्थः स्वर्गः,
स्वरव्ययं स्वर्गनाकत्रिदिवत्रिदशालया इत्यत्र कोशारम्भे एव अस्ति। स्वरशब्दस्य स्वर्ग इत्यर्थः। स्वर्गङ्गा, स्वर्गलोकगङ्गा। त्रिषु लोकेषु गङ्गा प्रवहति, स्वर्गलोके, भूलोके, पाताललोके। स्वर्गलोकस्य गङ्गां प्रविशति यथा हंसी, तथा तव कीर्तिः स्वर्गङ्गां प्रविशति। अर्थात तव कीर्तिः स्वर्गलोकपर्यन्तं व्याप्ता अस्ति इति भावः तत्र तेन प्रकाशनीयः अस्ति। तव कीर्तिः स्वर्गलोकपर्यन्तं व्याप्ता अस्ति, तव कीर्तिः हंसी इव गच्छति। कीर्तिः अपि श्वेतवर्णीया, हंसी अपि श्वेतवर्णीया। कीर्तिः कविसमयदृष्ट्या कीर्तेः श्वेतवर्णः, अकीर्तेः कृष्णवर्णः, पुण्यस्य श्वेतवर्णः, पापस्य कृष्णवर्णः। कविसमयः किमस्ति? कृष्णवर्णः। तस्मात् हंसं स्वीकृतवान् कवि। उपमानोपमेयोः एकं लिङ्गं भवति चेत् सौन्दर्यं वर्धते इति कारणात् हंसः इति वक्तुं शक्यं, तथापि हंसी इति कथ्यते। कालिदासोऽपि तथैव करोति सर्वत्र, लिङ्गसाम्यं सम्पादयति। अन्ये कवयः तथा न कुर्वन्ति, लिङ्गसाम्यं न सम्पादयति। उपमा यत्र सादृश्यलक्ष्मीरुल्लसति द्वयोः हंसीव कृष्णते कीर्तिः स्वर्गङ्गा अवगाहते। एतस्य विवरणं दीक्षितः एव कृतवान्। यत्र उपमानोपमेययोः हृदयाह्लादितया चारु सादृश्यम् उद्भूततया उल्लसति व्यङ्ग्यमर्यादां विना स्पष्टं प्रकाशते तत्र उपमालङ्कारः। यत्र उपमानं तथा उपमेयम् इत्यनयोः उपमानस्य उपमेयस्य च सहृदय आह्लादितया चारु सादृश्य, सहृदय हृदयस्य आह्लादकारकत्वात् सुन्दरं सादृश्य। सुन्दरं सादृश्यम् इत्यत्र तदेव प्रमाणम्। सहृदय हृदय आह्लादकत्वम् अस्ति चेत् सुन्दरं सादृश्यम्। सहृदय हृदय आह्लादकारकत्वं नास्ति चेत् न सुन्दरं सादृश्यम्। सहृदय हृदय आह्लादित्वात् चारु, चारु नाम रमणीयं, सादृश्यम् उद्भूततया उल्लसति। उद्भूततया शब्दस्य अर्थः अतिस्पष्टतया इत्यर्थः। व्यक्ततया, सुव्यक्ततया, उद्भूततया, सुव्यक्ततया इत्यर्थः। तस्य इतोपि स्पष्टीकरणं कृतवान्। व्यङ्ग्यमर्यादां विना स्पष्टं प्रकाशते। व्यङ्ग्यमर्यादां विना स्पष्टं प्रकाशते नाम व्यञ्जनया न प्रकाशते, अभिधया एव प्रकाशते इत्यर्थः। व्यङ्ग्यमर्यादां विना अर्थात् व्यङ्ग्यस्तरं विना वाच्यस्तरे एव लभ्यमानं सादृश्यम् इत्यर्थः। व्यङ्ग्यस्तरे सादृश्यं तिष्ठति चेत् अलङ्कारध्वनिः इति भवति। अलङ्कारः न भवति अयमर्थः, अलङ्कारध्वनिर्भवति। व्यङ्ग्यमर्यादां विना, व्यङ्ग्यस्तरं विना अर्थात् वाच्यस्तरे एव स्पष्टं प्रकाशते। अर्थात् वाचकशब्दः अस्ति चेत् स्पष्टं प्रकाशते। मुखचन्द्रो विराजते इत्यादिषु सादृश्यं व्यङ्ग्यम्। मुखं चन्द्रः इत्युक्तं किं कारणं? सादृश्यं स्वीकृत्य मुखं चन्द्रः इत्युक्तं। तत्र सादृश्यं व्यङ्ग्यम्। रूपकादि अन्यान्यालङ्कारेषु सादृश्यं व्यङ्ग्यं तिष्ठति। दीपकेऽपि तथैव सादृश्यं व्यङ्ग्यं तिष्ठति। सादृश्यं व्यङ्ग्यं भवति चेत् उपमालङ्कारः न भवति।
भिन्न अलङ्काराः तत्र तिष्ठति। दीपकालङ्कारेपि तथैव सादृश्यं व्यङ्ग्यं मदेन भाति कलभः प्रतापेन महीपति। किं जातं सादृश्यं व्यङ्ग्यं जातं भिन्नः अलङ्कारः अयम्। अलङ्कारशब्दस्य अर्थः स वाच्यस्तरे एव तिष्ठति, तदा एव अन्यमर्थम् अलङ्करोति। तस्मात् दीक्षितः स्पष्टीकरणं दत्तवान्। सादृश्यम् उद्भूततया उल्लसति, सादृश्यं सुव्यक्ततया दृश्यते इत्यस्य किं तात्पर्यं? व्यङ्ग्यमर्यादां विना स्पष्टं प्रकाशते। व्यङ्ग्यस्तरं विना एव सुस्पष्टं प्रकाशते। तत्र उपमालङ्कारः बहु स्पष्टमस्ति। उपमानस्य उपमेयस्य च मध्ये यत् सादृश्यं वर्णितं तत् सादृश्यं सुन्दरं भवेत्। सुन्दरम् इत्यत्र किं प्रमाणं? सहृदय आह्लादकारकत्वम् अस्ति चेत् तदेव। सहृदय आह्लादकारकत्वम् अस्ति इति कारणात् सुन्दरं यत् सादृश्यं तत् उद्भूततया उल्लसति चेत्, अर्थात् व्यङ्ग्यमर्यादां विना सुव्यक्तं प्रकाशते चेत्, अभिधया एव उच्यते चेत् इत्यर्थः। उपमालङ्कारः लक्षणया उच्यते चेत् किं कुर्मः? अभिधापुच्छभूता लक्षण, अभिधापुच्छभूता लक्षणा। तस्मात् लक्षणायाः अपि तत्र वाच्यस्तरे एव करणीयम्। काव्यवर्गीकरणकाले भवद्भिः दृष्टमस्ति, वाच्यातिशयिनीव्यङ्ग्ये ध्वनिस्तत् काव्यमुक्तम्। तथा उक्तवान् खलु वाच्यातिशयिनीव्यङ्ग्ये। तर्हि लक्ष्यातिशयिनीव्यङ्ग्ये चेत् किं? वाच्यातिशयिनी इत्यत्र लक्ष्यार्थोऽपि स्वीक्रियते इत्यर्थः। अभिधापुच्छभूता लक्षणम्। यत्रोपमानोपमेयोः सहृदय आह्लादितया चारुसादृश्यम् उद्भूततया उल्लसति, तथा व्यङ्ग्यमर्यादां विना स्पष्टं प्रकाशते, तत्र उपमालङ्कारः। बहु सरलमस्ति, किमपि बहु विवरणीयं नास्ति। हंसीव इत्यादुदाहरणम्। हंसीव कृष्णते कीर्ति स्वर्गं कामोगाते इति यद् वाक्यमस्ति, तादृशं वाक्यम् उदाहरणं भवति तस्य। इयञ्च पूर्णोपमा इत्युच्यते। उपमायां प्रकारद्वयम् अस्माभिः द्रष्टव्यम्। उपमायां प्रकारद्वयं भवति। पूर्णोपमा, लुप्तोपमा। इदानीं प्रतिपादिता उपमा पूर्णोपमा भवति। पूर्णोपमा लुप्तोपमा। लुप्तोपमायाः प्रकरणं किञ्चित् महत् विद्यते, सः परं प्रतिपादयिष्यति। इदानीं पूर्णोपमा प्रतिपाद्यते। उपमालङ्कारः तत्र पूर्णः इति वक्तव्ये तत्र चत्वारः अंशाः वाच्यस्तरे एव भवेत्, वाच्याः एव भवेयुः। अर्थात् उपमा पूर्णा इति वक्तव्ये चतुर्णाम् अंशानां प्रतिपादकाः शब्दाः भवेयुः। शब्दाः उपमानवाचकशब्दः, उपमेयवाचकशब्दः, साधारणधर्मवाचकशब्दः, पुनः सादृश्यवाचक। सादृश्यवाचकः शब्दः इवादिः, इव वत् इति उच्यते खलु, वदि प्रत्यय अथवा तुल्य समानादिप्रयोगः, यथा तथादिप्रयोगः भवेत्। उपमेयवाचकः विषयवाचकः शब्दः,
सः अपि भवेत्। उपमानवाचकः अपि भवेत्, चन्द्रादिपदप्रतिपादकः। पुनः साधारणधर्मः कः इत्यपि तत्र भवेत्। साधारणधर्मः नाम उपमाने उपमेये च सामान्यतया विद्यमानः धर्मः। साधारणधर्मः उपमाने उपमेये च कॉमन् कश्चन धर्मः। साधारणधर्मम् आश्रित्य एव सादृश्यमुच्यते खलु। द्वयोर्मध्ये धर्मयोः साम्यम् अस्ति चेत् सादृश्यं वक्तुं शक्यते। धर्मयोः सादृश्यम्। अयं शूरः सिंहैव अस्ति इत्यत्र सिंहे यत् शौर्यधर्मः दृष्टः, अस्मिन्नपि स एव धर्मः। साधारणः कश्चन धर्मः। साधारणधर्मम् आश्रित्य अस्माभिः सादृश्यम् उच्यते, शब्दतः प्रतिपाद्यते। तदा इवादिशब्दप्रयोगः भवति, यथा तथादि शब्दप्रयोगः भवति। साधारणधर्ममूलकमेव सादृश्यम्। साधारणधर्मवाचकः अपि तत्र भवेत्। अर्थात् उपमेयवाचकः, उपमानवाचकः, साधारणधर्मवाचकः, पुनः सादृश्यवाचकः इति चत्वारः अंशाः तत्र भवेयुः। चत्वारः अंशाः अस्मिन् अलङ्कारे वर्तन्ते एव, किन्तु तत्तत् प्रतिपादकाः शब्दाः भवन्ति इति नास्ति। मेघश्यामः इत्युच्यते, समासे भवद्भिः दृष्टं स्यात्। मेघश्यामः विग्रहवाक्यं कीदृशं भवति? मेघश्यामः इत्यत्र शालप्रांशु इत्यत्र कीदृशं विग्रहवाक्यं कृतं? शाल इव प्रांशु। तर्हि इव शब्दः लुप्तः अस्ति खलु समासे। तर्हि वाचकः लुप्तः इति वाचकः शब्दतः नास्ति। सादृश्यम् अर्थतः गम्यते। उपमावाचकः लुप्तो जातः। उपमावाचकः इति सः उच्यते, सादृश्यवाचकः। उपमावाचकः लुप्तः। मेघ इव श्यामः, मेघश्यामः। अस्मिन् पद्ये तु तथा नास्ति। चत्वारः अंशाः अपि सन्ति। उपमेयवाचकः अस्ति कीर्तिः, उपमानवाचकः अस्ति हंसि इति शब्दः। कीर्तेः वर्णनमिदानीं। कीर्तिः विषयः उपमेयः भवति, उपमानं भवति हंसि। कीर्तेः वर्णनार्थं स्वीकृतः अप्रकृतपदार्थः। साधारणधर्मः कः अस्ति? द्वयोः अपि साधारणधर्मः कः उक्तः अस्ति? स्वर्गङ्गा अवगाहनम्। स्वर्गङ्गावगाहनं साधारणधर्मः। हंसी अपि स्वर्गङ्गाप्रवेशं करोति, अस्य कीर्तिरपि स्वर्गङ्गाप्रवेशं करोति। स्वर्गङ्गाप्रवेशः साधारणधर्मः। सोऽपि उक्तः अस्ति शब्दतः, अर्थात् तत्प्रतिपादकः शब्दः अस्ति वाक्ये। उपमेयवाचकः अस्ति, उपमानवाचकः अस्ति, साधारणधर्मवाचकः अस्ति, उपमावाचकः अपि इव। एवं चत्वारः अंशाः अपि स्वशब्दतः प्रतिपादिताः। मेघश्यामः इत्यत्र उपमावाचकः नास्ति। शब्दतः न लब्धः अस्माकं समासे लुप्तः अस्ति शब्दः। अत्र तु इव इति प्रयोगः। हंसीव कृष्णते कीर्तिः स्वर्गङ्गाम् अवगाहते।
चतुर्णाम् अंशानामपि शब्दतः उल्लेखात् एषा पूर्णोपमा। दीक्षितः किं कथयति? हंसी कीर्तिः स्वर्गंगावगाहनम् इव शब्दः। हंसी उपमानवाचकः शब्दः, कीर्तिः उपमेयवाचकः शब्दः, स्वर्गंगावगाहनं साधारणधर्मः। साधारणधर्मः इति कथमुच्यते? अयं धर्मः कीर्तव्यपि अस्ति, हंस्यामपि अस्ति। स्वर्गंगावगाहनं, स्वर्गंगामवगाहते इति क्रियापदप्रयोगे एव कृतः शब्दः अस्ति। इव शब्दः, इव शब्दः अप्यस्ति, सादृश्यवाचकः, उपमावाचकः। इत्येतेषाम् उपमानोपमेय साधारणधर्म उपमावाचकानां चतुर्णामपि उपादानात् उपमान उपमेय साधारणधर्म उपमा वाचकाः ये शब्दाः सन्ति तेषां चतुर्णामपि उपादानात् स्वीकारात्। वाक्ये चतुर्णामपि शब्दानां स्वीकारः दृश्यते। तस्मात् पूर्णोपमा। कस्यचित् स्वीकारः न भवति चेत् लोपः जातः इति कारणात् लुप्तोपमा। तत् अग्रे प्रदर्शयिष्यते। हंसी कीर्तिः स्वर्गंगावगाहनम् इव शब्दः इत्येतेषाम् उपमान उपमेय साधारणधर्म उपमावाचकानां चतुर्णामपि उपादानात् एषा पूर्णोपमा इत्यन्वये। उपादानं नाम स्वीकारः, चतुर्णामपि स्वीकारात् एषा पूर्णोपमा भवति। तर्हि किं जातं? साधारणधर्म निमित्तकं यत् सादृश्यमस्ति तत् सादृश्यम् उपमानोपमेयोर्मध्ये वर्ण्यमानं सत् तत् यदि सुन्दरं भवति तर्हि तस्य उपमालङ्कारः इति नाम। उपमालङ्कारः वृथा सादृश्यमच्चेत् न भवति। एतत् पुष्पं तत् पुष्पमिव दृश्यते, एषः यथा उक्तवान् तथा सः अपि उक्तवान्। एतादृशं सादृश्यम् असुन्दरमिति सर्वैः ज्ञायते। असुन्दरं सादृश्यम्, असुन्दरं सादृश्यम् अन्विष्यन्ति तार्किकाः। असुन्दरं सादृश्यम् तार्किकाः सर्वदा तादृशम् अन्विष्यन्ति। कविवर्णनेऽपि तथैव स्वीकुर्वन्ति। मुखं चन्द्रैव राजते, किमर्थम् एवम् उक्तं? राजते इति लक्षणया दृश्यते। तर्हि मुखं चन्द्र एव इति कथं सङ्गमनं? पृथिवीत्वं साधारणधर्मः, मुखस्य चन्द्रस्य च एवं स्वीकुर्वन्ति। सुन्दरं सादृश्यं कवयः अन्विष्यन्ति, तार्किकाः असुन्दरमेव अन्विष्यन्ति। क्रमेलकः कण्टकमेव गाहते इति वर्णितवान् खलु कल्लणः। तद्वत् यः उष्ट्रः इत्युक्ते उष्ट्रः कदलीवने अपि कण्टकमेव अन्विष्यति खादितुं, कण्टकमेव भुङ्क्ते। मरुभूमौ कदलीवने अपि कण्टकमेव गाहते इति वर्णितः। सादृश्यं पदार्थः न भवति इति तार्किकाः। सादृश्यं पदार्थः न भवति, पदार्थत्वेन तस्य स्वीकारः नास्ति इति उक्तवन्तः खलु न्यायशास्त्रे उक्तवन्तः तार्किकाः। तत् पदार्थः भवति इति जगन्नाथपण्डितः विस्तरेण प्रतिपादितः।
सादृश्यं पदार्थः भवत्येव रसगंगाधरे अस्ति। रसगंगाधरे उपमा प्रकरणमस्ति। अस्माकं तत् मासत्रयं यावत् पाठः जातः। उपमा प्रकरणं मासत्रयं यावत् पाठः, तदपि प्रतिदिनं पाठः अस्माकम्। अर्थात् सप्ताहे 5 दिनेषु पाठः, तत् मासत्रयं। रसगंगाधरे विस्तरेण तत् अस्ति। उपमालङ्कारः केवलम् एकः अलङ्कारः। इतः परं किं वदति? केचन उक्तवन्तः अस्माकं स्पष्टता न जाता, अन्यदुदाहरणं किमपि अस्ति, तस्य क्वालिटी किञ्चित् भिन्नं भवतु इति उक्तवान्। तर्हि भिन्नं किञ्चित् वदामि। दीक्षिता साहित्यशास्त्रम् अधीतवन्तो वा? साहित्यशास्त्रं न अधीतवन्तः। भोजनानन्तरं किञ्चित् टैम् भवति, मध्याह्नकाले तदा किम् उक्तवन्तः साहित्यज्ञाः तदा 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 दृश्यते। ततः एव आगतं पाण्डित्यं। महताम् एतदेव महत्त्वं, महतां महत्त्वं। मीमांसाशास्त्रे PhD अस्ति तेषां। मीमांसा अन्यत्र अन्यत्र ततम् एक्स्टर्नल् MA कृतम्, अद्वैते इत्यादि एक्स्टर्नल्। साहित्ये किमपि नास्ति, मौखिकपाण्डित्यमेव तादृशम् आगतम्। अन्यदुदाहरणं ते यच्छन्ति। यथा वा गुणदोषौ बुधो गृह्णन् इन्दुक्ष्वेडा विवेश्वरः शिरसा श्लाघते पूर्वं परं कण्ठे नेच्छति। कोलयानन्दोदाहरण श्लोकः बहु रमणीयः। अत्र कश्चन बुधः विवेकी जनः वर्ण्यते। सः उपमेयः अस्ति। उपमानं प्रधानतः ईश्वरः अस्ति। गुणदोषौ बुधो गृह्णन् इन्दुक्ष्वेडा विवेश्वरः शिरसा श्लाघते पूर्वं परं कण्ठे नियच्छति। बुधः विद्वान् विवेकी यः अस्ति, सः कस्यचित् जनस्य गुणं दोषं च गृह्णाति। गुणं अपि गृह्णाति, दोषमपि गृह्णाति। नेगेटिव् पायिण्ट् यद्भवति तदपि गृह्णाति, दोषमपि गृह्णाति। पासिटिव् यद्भवति तदपि गृह्णाति। गुणदोषौ गृह्णाति। गुणञ्च दोषञ्च गुणदोषौ द्वितीया द्विवचनं। तस्मात् सः शिवः इव भवति। सत्यं शिवः अपि तथैव कृतः। शिवः किं कृतवान्? विषं चन्द्रञ्च गृहीतवान्, स्वीकृतवान्। बुधः किं करोति? कस्यचित् जनस्य गुणं दोषं च पश्यति, तत् सम्यक् अवधारयति। अवधार्य किं करोति? दोषं कण्ठे एव निगूहति, दोषं न प्रकाशयति। एषः एवं दुष्टः अस्ति इति न वदति। तस्य यत् प्लस् पायिण्ट् अस्ति, गुणांशः यः अस्ति, तं प्रकाशयति। शिवः किं कृतवान्? गरलं पीतवान्, तत् लोकप्रकाशनाय तत् न युक्तम् इति कारणात् किं कृतवान्? कण्ठे एव स्थगितवान्। लोके दर्शनयोग्यः यः चन्द्रः अस्ति, तं शिरसि स्थापितम्। शिरोधारणं कृतम्। उत्तमाङ्गम् इत्युच्यते खलु, उत्तमाङ्गं शिरःशीर्षम्। बुधः अपि तथैव। गुणः यदा भवति तदा
शिरसा श्लाघनं करोति। ओ भवतु सम्यक् अस्ति इति शिरः कम्पपूर्वकं श्लाघते। शिवः अपि चन्द्रं शिरसा श्लाघितवान्। गरलं किं कृतवान्? कण्ठे एव स्थगितवान्। बुधापि तथैव करोति। परस्य दोषं कण्ठे निगृह्णाति, निगूहति, वाचा न प्रकाशयति। दोषं तु गृह्णाति, तद् दोषग्रहणम् आवश्यकमेव। किमर्थम् आवश्यकं? दोषस्य त्यागार्थं दोषग्रहणम् आवश्यकम्। दोषग्रहणमेव न भवति चेत् सर्पमपि गृह्णीयात्। बहु स्मूत् अस्ति, कोमलः अस्ति सर्पः इति गृह्णीयात्। दोषः अपि ग्रहणीयः। किमर्थं? दोषत्यागार्थं। मया तादृशः दोषः न कर्तव्यः। दोषज्ञानं यावत्पर्यन्तं न भवति तावत्पर्यन्तं परिष्कारः न आरभ्यते। दोषस्य अङ्गीकारः परिष्कारारम्भस्य प्रथमसोपानः। दोष एव नाङ्गीक्रियते, मया कृतं सम्यगेव अस्ति उच्यते, तावत्पर्यन्तं सः स एव भवति। यो यच्छ्रद्धः स एव सः। तस्मात् विद्वान् विपश्चित् दोषज्ञः अमरकोशे। दोषज्ञः नाम सः किं फाल्ट् करोति पश्यामि, सः किं करोति पश्यामि इति दोषान्वेषणबुद्धिः न भवति। तत् कार्यमेव न करोति सः, किन्तु सः यत्किञ्चित् परिशीलयति चेत् सः अंशद्वयमपि गृह्णाति। ग्रहणसामर्थ्यमस्ति। दोषज्ञः इति शब्दस्य अर्थः पण्डितः। अत्र बिम्बप्रतिबिम्बभावेन उपमालङ्कारः साध्यते इति दीक्षितेन वर्णनीयमस्ति। बिम्बप्रतिबिम्बभावेन तदर्थं किञ्चित् प्रदर्शनीयम्। उपमेयः बुधः, उपमानम् ईश्वरः। ईश्वरः नाम अत्र शिवः इत्यस्मिन्नेव अर्थे अस्ति। दीक्षितस्य विवरणं मन्दं मन्दम् अवलोकयामः। अत्र यद्यपि उपमानोपमेययोः न एकः साधारणो धर्मः, एकः साधारणः धर्मः अस्ति चेत् एव सादृश्यं वक्तुं शक्यं खलु। सिंहेऽपि शौर्यमस्ति, अस्मिन् वीरेऽपि शौर्यमस्ति इति कारणात् अयं सिंहैव अस्ति इति वदामः। सिंहे शौर्यमस्ति, अस्मिन् बुद्धिमत्वमस्ति इति कारणात् साम्यमुच्यते इति न भवति खलु। एकः साधारणधर्मः भवेत्। बुधशिवयोर्मध्ये वस्तुतः एकः साधारणधर्मो नास्ति, अथापि भिन्नयोः साधारणधर्मयोः एकत्वम् अस्माभिः सम्पादितमस्ति। रेडिमेड् नासीत्, अस्माभिः सम्पादितमस्ति। एकः साधारणधर्मः अस्ति चेत् एव तुलनं भवति। अन्यथा एषः भीमैव अस्ति इति वक्तव्ये, तथा स्थूलकायः, तथा बलशालित्वम् आवश्यकम्। एषः भीमैव, भीमः बलशाली, एषः बुद्धिशाली, तस्मात् एषः भीमैव, तत् न भवति। भिन्नधर्मम् आश्रित्य तुलनं न शक्यते, तथा नास्ति जगति। तुलनप्रक्रिया एव एकसाधारणधर्मावलोकनेन भवति। दीक्षितैः उक्तम्। एकवारं तैः तत् ताम्बूलं यत् स्वीकृतमासीत् तत् बहिः निष्कास्य
सम्यक् इत्यादिकं कृत्वा उक्तं यद्यपि उपमानोपमेय साधारण धर्म यद्यपि उपमानोपमेयोः एकः साधारण धर्मः अत्र नास्ति तत् प्रदर्शयति कथं भिन्नौ धर्मौ कथम् इति दर्शयति उपमाने ईश्वरे चन्द्रगरलयोः ग्रहणम् उपमानः ईश्वराय अस्ति तत्र चन्द्रगरलयो गरलं नाम विषं चन्द्रगरलयोः ग्रहणम् चन्द्रगरलयोर्ग्रहणम् तयोर्मध्ये चन्द्रस्य शिरसा श्लाघनं वहनम् एतयोर्मध्ये किं जातं शिरसा श्लाघते पूर्वं श्लाघनक्रिया श्लाघनं चन्द्रस्य उत्तरस्य नेक्स्ट वन यदस्ति तस्य उत्तरं नाम नेक्स्ट वन तस्य गरलस्य विषस्य कंठे नियमनं संस्थापनं नियच्छति इत्यस्ति खलु नियमनं संस्थापनं सेकेंड वन गरलं यदस्ति तत् गरलस्य नियमनम् इति शब्दप्रयोगः संस्थापनम् इति भावः परम विवरणं पश्यामः उपमेय पदार्थः बुधः अस्ति उपमेये बुधे गुणदोषयोः ग्रहणं ग्रहणम् एक एव शब्दः गुणदोषयोः ग्रहणं ग्रहणं नाम ज्ञानं गुणदोषयोः ग्रहणं नाम ज्ञानम् अत्र ग्रहणं नाम उपादानमेव गुणदोषयोः ग्रहणम् तयोर्मध्ये पूर्वस्य गुणस्य शिरसा श्लाघनं पूर्वस्य गुणस्य प्रथमः गुणः तस्य श्लाघनं नाम वस्तुतः अत्र शिरःकम्पपूर्वकं शिरःकम्पेन अभिनन्दनम् अभिनन्दनं जाता तत्र प्रिंट मिस्टेक अस्ति भवतां ग्रन्थे उत्तरस्य दोषस्य नेक्स्ट पेज मध्ये अंतिम लाइन अंतिम पंक्तिः भवति प्रथमपंक्तिः न स्वीकरणीया उत्तरस्य दोषस्य कंठे नियमनं कंठादुपरि वाचा अनुद्घाटनम् अत्र विषस्य नियमनं नाम न अत्र विषम न भवति दोषः दोषस्य नियमनं नाम कंठादुपरि
वाचा अनुद्घाटनम्, कंठादुपरि वाचा अनुद्घाटनम्। तत्र दीक्षितः किं वक्तुम् इच्छति? गुणदोषौ गृह्णन् बुधः इन्दुक्ष्वेडौ गृह्णन् ईश्वरः इव। अत्र ग्रहणं नाम एका एव क्रिया उक्ता खलु। ग्रहणं नाम एका एव क्रिया अर्थद्वये भिन्नभिन्नार्थे अन्वयं प्राप्नोति। गृह्णन्, अत्र ग्रहणक्रिया उक्ता। ग्रहणक्रियायाः साक्षादर्थः अत्र उपादानम्। उपादानमर्थः अत्र ग्रहणक्रियायाः ज्ञानम्। साधारणधर्मः एकः नास्ति इति प्रतिपादयितुं इत्थं प्रदर्शयन् अस्ति। प्रयोगे तु तथैव अस्ति। गुणदोषौ गृह्णन् बुधः इन्दुक्ष्वेडौ गृह्णन् ईश्वरः इव। गृह्णन् इति एकमेव जातं, किन्तु ग्रहणशब्दस्य एकत्र उपादानार्थः एकत्र ज्ञानमर्थः। साधारणधर्मः भिन्नः अस्ति इति सिद्धं तर्हि। ततः परं किं जातं? शिरसा श्लाघते पूर्वमित्युक्तम्। चन्द्रं शिवः शिरसा श्लाघते नाम कः अर्थः? शिरसा वहति धरति इत्यर्थः। लक्षणया तथा अर्थः स्वीकरणीयः भवति। चन्द्रं न श्लाघते स, चन्द्रं धरति। चन्द्रस्य धारणं दृष्ट्वा कविः शिरसा श्लाघते इति वदति। तर्हि श्लाघनम् इति एकस्याः क्रियायाः अत्र वहनम् अर्थः, अत्र अभिनन्दनम् अर्थः। तथा वक्तव्यम् आपतितमेव अस्ति। एवं नियमनं, नियमनं यदस्ति कंठे नियच्छति, यमधातुः नियच्छति। नियमनम् अत्र संस्थापनम् इत्यर्थः। अत्र कंठादुपरि वाचा अनुद्घाटनम्। दोषं कंठात् उपरि न उद्घाटयति, न प्रकाशयति। दोषं कृतवान् अस्ति, किन्तु दोषभागं वाचा न प्रकाशयति। तस्मात् नियमनं नाम अप्रकाशनमित्यस्मिन् अर्थे अत्र पर्यवसितम्। अत्र संस्थापनमित्यस्मिन् अर्थे स्वीकृतम् शिवपक्षे। तर्हि किं जातम्? ईश्वरस्य गरलचन्द्रयोः ग्रहणं यदस्ति तत् बुधस्य दोषगुणग्रहणम् इव न भवति, भिन्नधर्मकत्वात्। एकः साधारणधर्मः अस्ति चेत् खलु उच्यते अस्माभिः अलङ्कारः, उपमालङ्कारः। एकः साधारणधर्मः नास्ति इति जातम् इदानीं। तर्हि अत्र यद्यप्युपमानोपमेयोः नैकः साधारणधर्मः, उपमाने ईश्वरे चन्द्रगरलयोर्ग्रहणम् उपादानमिति जातम्, तयोर्मध्ये पूर्वस्य चन्द्रस्य शिरसा श्लाघनं नाम तत् शिरसा वहनम् इत्यर्थे पर्यवसितम्। उत्तरस्य गरलस्य कंठे नियमनं संस्थापनमिति जातम्, उपमेये बुधे गुणदोषयोर्ग्रहणं तत् ज्ञानमित्यस्मिन् अर्थे पर्यवसितम्। गुणञ्च दोषञ्च जानाति खलु सः। ग्रहणं नाम ज्ञानार्थः। तयोर्मध्ये पूर्वस्य गुणस्य शिरसा श्लाघनम्। शिरसा श्लाघनं शब्दस्य अर्थः शिरः कंपेन अभिनन्दनम्। शिरसः एवं कंपेन बहु सम्यक् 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 इत्यादि रूपेण कंपनेन अभिनन्दनम्। तत्र श्लाघनं वहनं जातं शिवे, तत्र श्लाघनम् अभिनन्दनम्।
मूलार्थे एव भवति। पुनः कण्ठे दोषस्य नियमनम् इति तत्र कण्ठादुपरि वाचा अनुद्घाटनम् अप्रकाशनम्। तर्हि समाधानं किमित्येतन्ते दीक्षितः कथयति अत्र बिम्बप्रतिबिम्बभावः कविना अङ्गीकृतः अस्ति। कविः वाक्यकरणात् पूर्वमेव एतेषां मध्ये बिम्बप्रतिबिम्बभावम् अङ्गीकृतवान् अस्ति। बिम्बप्रतिबिम्बभावस्य लक्षणं वदति दीक्षितः अत्र अग्रिमपुटे अस्ति, किञ्चित् मध्यभागे अस्ति। पश्यन्तु, वस्तुतः दृश्यते वा पङ्क्तिः? वस्तुतः भिन्नयोरप्युपमानोपमेयधर्मयोः परस्परसादृश्यात् अभिन्नयोः पृथगुपादानं बिम्बप्रतिबिम्बभावः इत्यालङ्कारिकसमयः। वस्तुतः भिन्नयोः, वास्तविकतया द्वौ पदार्थौ भिन्नौ। द्वौ पदार्थौ भिन्नौ। वस्तुतः भिन्नयोः उपमानोपमेयधर्मयोः, उपमानस्य उपमेयस्य च यौ धर्मौ तौ भिन्नौ। भीमः बलशाली, धर्मराजा बुद्धिशाली, भिन्नमेव धर्मौ। अथापि कथञ्चित् साम्यं वक्तव्यमस्माभिः, साधनीयं। कथमेतत् इति चेत् भिन्नयोः उपमानोपमेयधर्मयोः परस्परसादृश्यात् अभिन्नयोः यौ साधारणधर्मौ स्तः अत्र पदार्थः। अयम् उपमानपदार्थः, अयम् उपमेयपदार्थः। उपरि स्तः द्वौ पदार्थ। एतयोर्मध्ये साम्यं सम्पादनीयं। तस्मात् अस्माभिः किं करणीयमस्ति? साधारणधर्मयोर्मध्ये साम्यं सम्पादनीयं। साधारणधर्मयोः साम्यं। वस्तुतः भिन्नौ साधारणधर्मौ, अथापि सादृश्यात् अभिन्नौ। सादृश्यात् अभिन्नौ। इदानीं पदार्थयोर्मध्ये सादृश्यं न उच्यते, पदार्थानां साधारणधर्मौ यौ स्तः तयोः सादृश्यं। कथञ्चित् सादृश्यं सम्पाद्यते। भिन्नयोः साधारणधर्मयोः सादृश्यम्। भिन्नयोः साधारणं सादृश्यं स्वीकृत्य तत् भिन्नैः शब्दैः वदति। अभिन्नयोः पृथक् सादृश्यात् अभिन्नयोः पृथक् उपादानं पृथक् कृत्वा स्वीकारः वाक्ये। बिम्बप्रतिबिम्बभावः। वस्तुतः भिन्नयोः साधारणधर्मयोः सादृश्यात् अभिन्नयोः भिन्नौ धर्मौ, किन्तु धर्मयोर्मध्ये सादृश्यमस्ति इति कारणात् अभिन्नौ इत्यर्थः। एवं कविः चिन्तितवान् वाक्यकरणात् पूर्वं। तौ धर्मौ सः पृथक् शब्दैः प्रतिपादयेत्। अत्र किम् अस्ति? बुधः ईश्वरः, एतयोर्मध्ये सादृश्यवर्णनकाले किं कृतवान् सः? चन्द्रः गुणः, गरलं दोषः, एतेषां साधारणधर्माः वस्तुतः एते वस्तुतः भिन्नाः धर्माः खलु। चन्द्रः अन्यः, गुणः अन्यः, गरलमन्यत्,
दोषः अन्यः। अयं बालकः सिंहैवास्ति इति कथने सिंहे कोऽपि भिन्नः धर्मः, बालके भिन्नः धर्मः इति नास्ति। उभयत्र शौर्यं धर्मः। अत्र प्रकरणे तथा नास्ति। शिवे चन्द्रस्य गर्भस्य च बुधे दोषस्य गुणस्य च ग्रहणम् इत्युक्तम्। तस्मात् किं जातं, कविः चिन्तितवान् चन्द्रः गुणः एतौ समाः, तयोर्मध्ये साम्यमस्ति, प्रकाशनयोग्यत्वात्, लोके आह्लादकारकत्वात् इत्यादि भिन्न भिन्न कारणानि सः कल्पयति कविः। दोषस्य च गरलस्य च साम्यं दुष्परिणामजनकत्वात् इति भिन्नानामपि अंशानां साधारणधर्मे सादृश्यं सम्पादयति कविः।